श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। अनयेनाभिसम्पन्नम्। अनयेनाभिसम्पन्नम्। अर्थहीनमनुव्रते। अर्थहीनम् अनुव्रते। अनयेनाभिसम्पन्नम्। अनयेनाभिसम्पन्नम्। अर्थहीनम् अनुव्रते। अर्थहीनम् अनुव्रते। नाशयाम्यहमद्य त्वाम्। नाशयाम्यहमद्य त्वाम्। सूर्यसन्ध्यामिवौजसा। सूर्यसन्ध्यामिवौजसा। नाशयाम्यहमद्य त्वाम्। नाशयाम्यहमद्य त्वाम्। सूर्यसन्ध्यामिवौजसा। सूर्यसन्ध्यामिवौजसा। अनयेनाभिसम्पन्नम् अर्थहीनमनुव्रते नाशयाम्यहमद्य त्वाम् सूर्यसन्ध्यामिवौजसा। इत्युक्त्वा मैथिलीं राजा। इत्युक्त्वा मैथिलीं राजा। रावणः शत्रुरावणः। रावणः शत्रुरावणः। इत्युक्त्वा मैथिलीं राजा। इत्युक्त्वा मैथिलीं राजा। रावणः शत्रुरावणः। रावणः शत्रुरावणः। सन्दिदेश ततः सर्वा। सन्दिदेश ततः सर्वा। राक्षसीर्घोरदर्शनाः। राक्षसीर्घोरदर्शनाः। सन्दिदेश ततः सर्वा। सन्दिदेश ततः सर्वा। राक्षसीर्घोरदर्शनाः। राक्षसीर्घोरदर्शनाः। इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिदेश ततः सर्वा राक्षसीर्घोरदर्शनाः। एकाक्षीमेककर्णां च। एकाक्षीमेककर्णां च। कर्णप्रावरणां तथा। कर्णप्रावरणां तथा। एकाक्षीमेककर्णां च। एकाक्षीमेककर्णां च। कर्णप्रावरणां तथा। कर्णप्रावरणां तथा। गोकर्णीं हस्तिकर्णीं च। गोकर्णीं हस्तिकर्णीं च। लम्बकर्णीम् अकर्णिकाम्। लम्बकर्णीम् अकर्णिकाम्। गोकर्णीं हस्तिकर्णीं च। गोकर्णीं हस्तिकर्णीं च। लम्बकर्णीम् अकर्णिकाम्। लम्बकर्णीम् अकर्णिकाम्। एकाक्षीमेककर्णां च कर्णप्रावरणां तथा गोकर्णीं हस्तिकर्णीं च लम्बकर्णीम् अकर्णिकाम्। हस्तिपाद्यश्वपाद्यौ च। हस्तिपाद्यश्वपाद्यौ च। गोपदीं पादचूलिकाम्। गोपदीं पादचूलिकाम्। हस्तिपाद्यश्वपाद्यौ च। हस्तिपाद्यश्वपाद्यौ च। गोपदीं पादचूलिकाम्। गोपदीं पादचूलिकाम्। एकाक्षीमेकपादीं च। एकाक्षीमेकपादीं च। ऋतुपादीम् अपादिकाम्। ऋतुपादीम् अपादिकाम्। एकाक्षीमेकपादीं च। एकाक्षीमेकपादीं च। ऋतुपादीम् अपादिकाम्। ऋतुपादीम् अपादिकाम्। हस्तिपाद्यश्वपाद्यौ च गोपदीं पादचूलिकाम्। एकाक्षीमेकपादीं च ऋतुपादीम् अपादिकाम्। अतिमात्रशिरोग्रीवाम्। अतिमात्रशिरोग्रीवाम्। अतिमात्रकुचोदरीम्। अतिमात्रकुचोदरीम्। अतिमात्रशिरोग्रीवाम्। अतिमात्रशिरोग्रीवाम्। अतिमात्रकुचोदरीम्। अतिमात्रकुचोदरीम्। अतिमात्रास्य नेत्रां च। अतिमात्रास्य नेत्रां च। दीर्घजिह्वा अजिह्विकाम्। दीर्घजिह्वामजिह्विकाम्। अतिमात्रास्य नेत्रां च। अतिमात्रास्य नेत्रां च। दीर्घजिह्वाम् अधिज्विकाम्। दीर्घजिह्वामजिह्विकाम्। अतिमात्रशिरोग्रीवाम्। अधिमात्रकुचोदरीम् अधिमात्रास्य नेत्रां च दीर्घजिह्वामजिह्विकाम् अनासिकां सिंहमुखीम् अनासिकां सिंहमुखीम् गोमुखीं सूकरीमुखीम् गोमुखीं सूकरीमुखीम् अनासिकां सिंहमुखीम् अनासिकां सिंहमुखीम् गोमुखीं सूकरीमुखीम् गोमुखीं सूकरीमुखीम् यथा मद्वशगा सीता यथा मद्वशगा सीता क्षिप्रं भवति जानकी क्षिप्रं भवति जानकी यथा मद्वशगा सीता यथा मद्वशगा सीता क्षिप्रं भवति जानकी क्षिप्रं भवति जानकी अनासिकां सिंहमुखीं गोमुखीं सूकरीमुखीं यथा मद्वशगा सीता क्षिप्रं भवति जानकी तथा कुरुत राक्षस्यः तथा कुरुत राक्षस्यः सर्वा क्षिप्रं समेत्य च सर्वा क्षिप्रं समेत्य च तथा कुरुत राक्षस्यः तथा कुरुत राक्षस्यः सर्वा क्षिप्रं समेत्य च सर्वा क्षिप्रं समेत्य च प्रतिलोमानुलोमैश्च प्रतिलोमानुलोमैश्च सामदानादिभेदनैः सामदानादिवेदनैः प्रतिलोमानुलोमैश्च प्रतिलोमानुलोमैश्च सामदानादिभेदनैः सामदानादिवेदनैः तदा कुरुत राक्षस्यः सर्वा क्षिप्रं समेत्य च प्रतिलोमानुलोमैश्च सामदानादिवेदनैः आवर्जयत वैदेहीम् आवर्जयत वैदेही दण्डस्योद्यमनेन च दण्डस्योद्यमनेन च आवर्जयत वैदेहीम् आवर्जयत वैदेही दण्डस्योद्यमनेन च दण्डस्योद्यमनेन च इति प्रतिसमादिश्य इति प्रतिसमादिश्य राक्षसेन्द्रः पुनः पुनः राक्षसेन्द्र पुनः पुनः इति प्रतिसमादिश्य इति प्रतिसमादिश्य राक्षसेन्द्रः पुनः पुनः राक्षसेन्द्र पुनः पुनः आवर्जयत वैदेही दण्डस्योद्यमनेन च इति प्रतिसमादिश्य राक्षसेन्द्र पुनः पुनः काममन्युपरीतात्मा काममन्युपरीतात्मा जानकीं पर्यतर्जयत् जानकीं पर्यतर्जयत् काममन्युपरीतात्मा काममन्युपरीतात्मा जानकीं पर्यतर्जयत् जानकीं पर्यतर्जयत् उपगम्य ततः क्षिप्रम् उपगम्य ततः क्षिप्रम् राक्षसी धान्यमालिनी राक्षसी धान्यमालिनी उपगम्य ततः क्षिप्रम् उपगम्य ततः क्षिप्रम् राक्षसी धान्यमालिनी राक्षसी धान्यमालिनी काममन्युपरीतात्मा जानकीं पर्यतर्जयत् उपगम्य ततः क्षिप्रम् राक्षसी धान्यमालिनी परिष्वज्य दशग्रीवम् परिष्वज्य दशग्रीवम् इदं वचनमब्रवीत् इदं वचनमब्रवीत् परिष्वज्य दशग्रीवम् परिष्वज्य दशग्रीवम् इदं वचनमब्रवीत् इदं वचनमब्रवीत् मया क्रीड महाराज मया क्रीड महाराज सीतया किं तवानया सीतया किं तवानया मया क्रीड महाराज मया क्रीड महाराज सीतया किं तवानया सीतया किं तवानया परिष्वज्य दशग्रीवम् इदं वचनमब्रवीत् मया क्रीड महाराज सीतया किं तवानया विवर्णया कृपणया विवर्णया कृपणया मानुष्या राक्षसेश्वर मानुष्या राक्षसेश्वर विवर्णया कृपणया विवर्णया कृपणया मानुष्या राक्षसेश्वर मानुष्या राक्षसेश्वर नूनमस्या महाराज नूनमस्य महाराज न दिव्यान् भोगसत्तमान् न दिव्यान् भोगसत्तमान्। राक्षसत्तमान्। नूनमस्या महाराज। नूनमस्या महाराज। न दिव्यान् भोगसत्तमान्। न दिव्यान् भोगसत्तमान्। विवर्णया कृपणया मानुष्या राक्षसेश्वर। नूनमस्या महाराज। न दिव्यान् भोगसत्तमान्। विददात्यमरश्रेष्ठः। विददात्यमरश्रेष्ठः। तव बाहुबलार्जितान्। तव बाहुबलार्जितान्। विदधात्यमरश्रेष्ठः। विददात्यमरश्रेष्ठः। तव बाहुबलार्जितान्। तव बाहुबलार्जितान्। अकामां कामयानस्य। अकामां कामयानस्य। शरीरमुपतप्यते। शरीरमुपतप्यते। अकामां कामयानस्य। अकामां कामयानस्य। शरीरमुपतप्यते। शरीरमुपतप्यते। विदधात्यमरश्रेष्ठः तव बाहुबलार्जितान्। अकामां कामयानस्य शरीरमुपतप्यते। इच्छन्तीं कामयानस्य। इच्छन्तीं कामयानस्य। प्रीतिर्भवति शोभना। प्रीतिर्भवति शोभना। इच्छन्तीं कामयानस्य। इच्छन्तीं कामयानस्य। प्रीतिर्भवति शोभना। प्रीतिर्भवति शोभना। एवमुक्तस्तु राक्षस्य। एवमुक्तस्तु राक्षस्य। समुक्षिप्तस्ततो बली। समुक्षिप्तस्ततो बली। एवमुक्तस्तु राक्षस्य। एवमुक्तस्तु राक्षस्य। समुक्षिप्तस्ततो बली। समुक्षिप्तस्ततो बली। इच्छन्तीं कामयानस्य प्रीतिर्भवति शोभना। एवमुक्तस्तु राक्षस्य समुक्षिप्तस्ततो बली। प्रहसन्मेघसङ्काशः। प्रहसन्मेघसङ्काशः। राक्षसः स न्यवर्तत। राक्षसः स न्यवर्तत। प्रहसन्मेघसङ्काशः। प्रहसन्मेघसङ्काशः। राक्षसः स न्यवर्तत। राक्षसः स न्यवर्तत। प्रस्थितः स दशग्रीवः। प्रस्थितः स दशग्रीवः। कम्पयन्निव मेदिनीम्। कम्पयन्निव मेदिनीम्। प्रस्थितः स दशग्रीवः। प्रस्थितः स दशग्रीवः। कम्पयन्निव मेदिनीम्। कम्पयन्निव मेदिनीम्। प्रहसन्मेघसङ्काशः राक्षसः स न्यवर्तत। प्रस्थितः स दशग्रीवः। कम्पयन्निव मेदिनीम्। ज्वलद्भास्करवर्णाभम्। ज्वलद्भास्करवर्णाभम्। प्रविवेश निवेशनम्। प्रविवेश निवेशनम्। ज्वलद्भास्करवर्णाभम्। ज्वलद्भास्करवर्णाभम्। प्रविवेश निवेशनम्। प्रविवेश निवेशनम्। देवगन्धर्वकन्याश्च। देवगन्धर्वकन्याश्च। नागकन्याश्च सर्वतः। नागकन्याश्च सर्वतः। देवगन्धर्वकन्याश्च। देवगन्धर्वकन्याश्च। नागकन्याश्च सर्वतः। नागकन्याश्च सर्वतः। परिवार्य दशग्रीवम्। परिवार्य दशग्रीवम्। विविशुस्तद्गृहोत्तमम्। विविशुस्तद्गृहोत्तमम्। परिवार्य दशग्रीवम्। परिवार्य दशग्रीवम्। विविशुस्तद्गृहोत्तमम्। विविशुस्तद्गृहोत्तमम्। ज्वलद्भास्करवर्णाभम् प्रविवेश निवेशनम्। देवगन्धर्वकन्याश्च नागकन्याश्च सर्वतः। परिवार्य दशग्रीवम् विविशुस्तद्गृहोत्तमम्। समैथिलीं धर्मपरामवस्थिताम्। समैथिलीं धर्मपरामवस्थिताम्। प्रवेपमानां परिभत्स्य रावणः। प्रवेपमानां परिभत्स्य रावणः। समैथिलीं धर्मपरामवस्थिताम्। समैथिलीं धर्मपरामवस्थिताम्। प्रवेपमानां परिभत्स्य रावणः। प्रवेपमानां परिभत्स्य रावणः। विहाय सीता मदनेन मोहितः। विहाय सीता मदनेन मोहितः। स्वमेव वेश्म प्रविवेश भास्वरम्। स्वमेव वेश्म प्रविवेश भास्वरम्। विहाय सीता मदनेन मोहितः। विहाय सीता मदनेन मोहितः। स्वमेव वेश्म प्रविवेश भास्वरम्। स्वमेव वेश्म प्रविवेश भास्वरम्। स मैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिभत्स्य रावणः। विहाय सीता मदनेन मोहितः। स्वमेव वेश्म प्रविवेश भास्वरम्। इत्यार्षे इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये वाल्मीकीये आदिकाव्ये आदिकाव्ये चतुर्विंशतिसहस्रिकायां चतुर्विंशतिसहस्रिकायां संहितायां संहितायां सुन्दरकाण्डे सुन्दरकाण्डे मासद्वयावधिकरणं नाम मासद्वयावधिकरणं नाम द्वाविंशः सर्गः। द्वाविंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।